देवः सर्वभूतानाम् आत्मा ह्याराध्य एव च गुणातीतो गुणात्मा च स मे नागः प्रसीदतु स मे नागः प्रसीदतु हृदयस्थोऽपि दूरस्थः मायावी सर्वदेहिनां योगिनां चित्तगम्यस्तु स मे नागः प्रसीदतु स मे नागः प्रसीदतु सहस्रशीर्षः सर्वात्मा सर्वाधारा परशिवः महाविशास्य जनकः स मे नागः प्रसीदतु स मे नागः प्रसीदतु कात्रवेयो महासत्त्वः कालकूटमुखाम्बुजः सर्वाभीष्टप्रदो देवः स मे नागः प्रसीदतु स मे नागः प्रसीदतु पातालनिलयो देवः पद्मनाभः सुखप्रदः सर्वाभीष्टप्रदो यस्तु स मे नागः प्रसीदतु स मे नागः प्रसीदतु नागनारीरतो दक्षो नारदादिषु पूजितः सर्वारिष्टहरो यस्तु स मे नागः प्रसीदतु स मे नागः प्रसीदतु पृथाकुदेव सर्वात्मा सर्वशास्त्रार्थपारगः प्रारब्धपापहन्ता च स मे नागः प्रसीदतु स मे नागः प्रसीदतु लक्ष्मीपते सम्पर्यङ्कः शम्भो सर्वाङ्गभूषणः यो देवः पुत्रदो नित्यं स मे नागः प्रसीदतु स मे नागः प्रसीदतु पणीशः परमोदारः शापपापनिवारकः सर्वपापहरो यस्तु स मे नागः प्रसीदतु स मे नागः प्रसीदतु सर्वमङ्गलदो नित्यं सुखदो भुजगेश्वरः यशः कीर्तिं च विपुलां श्रियमायुः प्रयच्छतु श्रियमायुः प्रयच्छतु मनोवाकायजनितं जन्म जन्मान्तरार्जितं यत्पापं नागदेवेश विलयं यातु सम्प्रति विलयं यातु सम्प्रति निरोगं देहपुष्टिं च सर्ववश्यौधनागमं पशुधन्याभिवृद्धिं च यशोवृद्धिं च शाश्वतम् निरोगं देहपुष्टिं च सर्ववश्यौधनागमं पशुधान्याभिवृद्धिं च यशोवृद्धिं च शाश्वतम् यशोवृद्धिं च शाश्वतम् परवाक्संविनी विद्यां वाग्वित्वं सूक्ष्मबुद्धितं पुत्रं वशङ्करं श्रेष्ठं देहि मे भक्तवत्सला परव्याक्संविनीं विद्यां वाग्मित्वं सूक्ष्मबुद्धितां पुत्रं वशङ्करं श्रेष्ठं देहि मे भक्तवत्सला देहि मे भक्तवत्सला यो देवः सर्वभूतानाम् आत्मा ह्याराध्य एव च
गुणातीतो गुणात्मा च समे नागः प्रसीदतु समे नागः प्रसीदतु हृदयस्थोऽपि दूरस्थः मायावी सर्वदेहिनां योगिनां चित्तगम्यस्तु समे नागः प्रसीदतु समे नागः प्रसीदतु सहस्रशीर्षः सर्वात्मा सर्वाधारा परशिवः महाविशास्य जनकः समे नागः प्रसीदतु समे नागः प्रसीदतु कात्रवेयो महासत्त्वः कालकूटमुखाम्बुजः सर्वाभीष्टप्रदो देवः समे नागः प्रसीदतु समे नागः प्रसीदतु पातालनिलयो देवः पद्मनाभः सुखप्रदः सर्वाभीष्टप्रदो यस्तु समे नागः प्रसीदतु समे नागः प्रसीदतु नागनारीरतो दक्षो नारदादिसुपूजितः सर्वारिष्टहरो यस्तु समे नागः प्रसीदतु समे नागः प्रसीदतु पृदाकुदेव सर्वात्मा सर्वशास्त्रार्थपारगः प्रारब्धपापहन्ता च समे नागः प्रसीदतु समे नागः प्रसीदतु लक्ष्मीपते सम्पर्यङ्कः शम्भो सर्वाङ्गभूषणः यो देवः पुत्रदो नित्यं समे नागः प्रसीदतु समे नागः प्रसीदतु पणीशः परमोदारः शापपापनिवारकः सर्वपापहरो यस्तु समे नागः प्रसीदतु समे नागः प्रसीदतु सर्वमङ्गलदो नित्यं सुखदो भुजगेश्वरः यशकीर्तिं च विपुलां श्रियमायुः प्रयच्छतु श्रियमायुः प्रयच्छतु मनोवाकायजनितं जन्म जन्मान्तरार्जितं यत्पापं नागदेवेश विलयं यातु सम्प्रति विलयं यातु सम्प्रति नीरोगं देहपुष्टिं च सर्ववश्यौधनागमं पशुधन्याभिवृद्धिं च यशोवृद्धिं च शाश्वतं नीरोगं देहपुष्टिं च सर्ववश्यौधनागमं पशुधान्याभिवृद्धिं च यशोवृद्धिं च शाश्वतं यशोवृद्धिं च शाश्वतं परवाक्संविनी विद्यां वाग्वित्वं सूक्ष्मबुद्धितं पुत्रं वशङ्करं श्रेष्ठं देहि मे भक्तवत्सला परव्याक्संविनीं विद्यां वाग्मित्वं सूक्ष्मबुद्धितां पुत्रं वशङ्करं श्रेष्ठं देहि मे भक्तवत्सला देहि मे भक्तवत्सला यो देवः सर्वभूतानाम् आत्मा ह्याराध्य एव च
गुणातीतो गुणात्मा च स मे नागः प्रसीदतु स मे नागः प्रसीदतु हृदयस्थोऽपि दूरस्थः मायावी सर्वदेहिनां योगिनां चित्तगम्यस्तु स मे नागः प्रसीदतु स मे नागः प्रसीदतु सहस्रशीर्षः सर्वात्मा सर्वाधारा परशिवः महाविशास्य जनकः स मे नागः प्रसीदतु स मे नागः प्रसीदतु काद्रवेयो महासत्त्वः कालकूटमुखाम्बुजः सर्वाभीष्टप्रदो देवः स मे नागः प्रसीदतु स मे नागः प्रसीदतु पातालनिलयो देवः पद्मनाभः सुखप्रदः सर्वाभीष्टप्रदो यस्तु स मे नागः प्रसीदतु स मे नागः प्रसीदतु नागनारीरतो दक्षो नारदादिसुपूजितः सर्वारिष्टहरो यस्तु स मे नागः प्रसीदतु स मे नागः प्रसीदतु पृदाकुदेव सर्वात्मा सर्वशास्त्रार्थपारगः प्रारब्धपापहन्ता च स मे नागः प्रसीदतु स मे नागः प्रसीदतु लक्ष्मीपते सम्पर्यङ्कः शम्भो सर्वाङ्गभूषणः यो देवः पुत्रदो नित्यं स मे नागः प्रसीदतु स मे नागः प्रसीदतु पणीशः परमोदारः शापपापनिवारकः सर्वपापहरो यस्तु स मे नागः प्रसीदतु स मे नागः प्रसीदतु सर्वमङ्गलदो नित्यं सुखदो भुजगेश्वरः यशः कीर्तिं च विपुलां श्रियमायुः प्रयच्छतु श्रियमायुः प्रयच्छतु मनोवाकायजनितं जन्म जन्मान्तरार्जितं यत्पापं नागदेवेश विलयं यातु सम्प्रति विलयं यातु सम्प्रति निरोगं देहपुष्टिं च सर्ववश्यौधनागमं पशुधन्याभिवृद्धिं च यशोवृद्धिं च शाश्वतं निरोगं देहपुष्टिं च सर्ववश्यौधनागमं पशुधान्याभिवृद्धिं च यशोवृद्धिं च शाश्वतं यशोवृद्धिं च शाश्वतं परवाक्संविनी विद्यां वाग्वित्वं सूक्ष्मबुद्धितं पुत्रं वशङ्करं श्रेष्ठं देहि मे भक्तवत्सला परव्याक्संविनीं विद्यां वाग्मित्वं सूक्ष्मबुद्धितां पुत्रं वशङ्करं श्रेष्ठं देहि मे भक्तवत्सला देहि मे भक्तवत्सला यो देवः सर्वभूतानाम् आत्मा ह्याराध्य एव च गुणातीतो गुणात्मा च स मे नागः प्रसीदतु
स मे नागः प्रसीदतु। हृदयस्थोऽपि दूरस्थः मायावी सर्वदेहिनां योगिनां चित्तगम्यस्तु स मे नागः प्रसीदतु, स मे नागः प्रसीदतु। सहस्रशीर्षः सर्वात्मा सर्वाधारः शिवः महाविशास्य जनकः स मे नागः प्रसीदतु, स मे नागः प्रसीदतु। कात्रवेयो महासत्त्वः कालकूटमुखाम्बुजः सर्वाभीष्टप्रदो देवः स मे नागः प्रसीदतु, स मे नागः प्रसीदतु। पातालनिलयो देवः पद्मनाभः सुखप्रदः सर्वाभीष्टप्रदो यस्तु स मे नागः प्रसीदतु, स मे नागः प्रसीदतु। नागनारीरतो दक्षो नारदादिषु पूजितः सर्वारिष्टहरो यस्तु स मे नागः प्रसीदतु, स मे नागः प्रसीदतु। पृथाकुदेव सर्वात्मा सर्वशास्त्रार्थपारगः प्रारब्धपापहन्ता च स मे नागः प्रसीदतु, स मे नागः प्रसीदतु। लक्ष्मीपते सम्पर्यङ्कः शम्भो सर्वाङ्गभूषणः यो देवः पुत्रदो नित्यं स मे नागः प्रसीदतु, स मे नागः प्रसीदतु। पणीशः परमोदारः शापपापनिवारकः सर्वपापहरो यस्तु स मे नागः प्रसीदतु, स मे नागः प्रसीदतु। सर्वमङ्गलदो नित्यं सुखदो भुजगेश्वरः यशः कीर्तिं च विपुलां श्रियमायुः प्रयच्छतु, श्रियमायुः प्रयच्छतु। मनोवाकायजनितं जन्म जन्मान्तरार्जितं यत्पापं नागदेवेश विलयं यातु सम्प्रति, विलयं यातु सम्प्रति। निरोगं देहपुष्टिं च सर्ववश्यौधनागमं पशुधन्याभिवृद्धिं च यशोवृद्धिं च शाश्वतम्। निरोगं देहपुष्टिं च सर्ववश्यौधनागमं पशुधान्याभिवृद्धिं च यशोवृद्धिं च शाश्वतम्, यशोवृद्धिं च शाश्वतम्। परवाक्संविनी विद्यां वाग्वित्वं सूक्ष्मबुद्धितं पुत्रं वशङ्करं श्रेष्ठं देहि मे भक्तवत्सला। परव्याक्संविनीं विद्यां वाग्मित्वं सूक्ष्मबुद्धितां पुत्रं वशङ्करं श्रेष्ठं देहि मे भक्तवत्सला, देहि मे भक्तवत्सला। इति श्रीनागेश्वरस्तुति सम्पूर्णम्।